रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिवन्तोऽष्टूयमानोऽप्यगुणो विभृविजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणस्य द्वितीयं पादं पठन्तः स्मः। अस्य द्वितीयस्य पादस्य प्रथमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। अस्मिन् प्रथमे पाठे तत्र सर्वादौ वयं सूत्रं पठितवन्तः। कृहृभ्याम् एणुः, कृहृभ्याम् एणुः इति। कृ अपि च हृ इति धातुद्वयात् एणुः इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। अत्र करेणुः हरेणुः इति उदाहरणद्वयं साधितं। हरेणुर्नाम गन्धद्रव्यम् इति पठितं। करेणुः इत्येतस्य तु गजः इत्यादि इति अर्थः तत्र व्याख्यायां दृष्टः। तदनन्तरं हनिकुशि नीरमिकाशिभ्यः क्थन् इति क्थन् प्रत्ययविधायकं सूत्रं पठितम्। अस्य तत्र अर्थः दृष्टः यत् हन्यादिभ्यः क्थन् इति प्रत्ययः भवति तावदेव। हतः, हथः, कुष्ठः, नीथः, रथः, काष्ठम् इमानि उदाहरणानि अत्र साधितानि। ततः अवेभृञः इति सूत्रं पठितम्। अवे उपपदे सति भृञ धातोः क्थन् इति प्रत्ययः भवति अवभृतः इति रूपं साधितम्। ततः उषिकुषिगार्तिभ्यस्थन् इति सूत्रं पठितम्। उष्यादिभ्यः तत्र थन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। तत्र ओष्ठः, कोष्ठं, गाथा, अर्थः, शोथः अपि बाहुलकात् भवति इति तत्र उक्तम्। तदनन्तरं सर्तेर्णित् इति अग्रिमं सूत्रम् अस्माभिः पठितं। सृधातोः यः थन् भवति तस्य णिद्वद्भावः अत्र अतिदिश्यते वृद्ध्यर्थः। अतः सार्थः समूहः इति उदाहरणं, नाम सार्थः इति उदाहरणं तत्र वृद्धियुक्तं दृष्टं। ततः जृङ्भ्यामूथन् इति अग्रिमं सूत्रं वयं पठितवन्तः। जृ इति धातोः ऋ इति धातोः च ऊथन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। जरूथम् अर्थात् मांसं, वरूथः रथगुप्तौ न इति जरूथं वरूथः इति रूपद्वयम् अत्र अस्माभिः साधितं। ततः तत्र पातृतुदिवचि रीचि सिचिभ्यः थक् इति अग्रिमं सूत्रं पठितम्। अत्र पादिभ्यः धातुभ्यः थक् इति प्रत्ययः भवति। पीथः, पीथं, ततः तुत्थः, तुद् धातुः तुत्थः इति साधितः खलु। तर्हि तृधातोः तीर्थम् इति रूपं। तुद् धातोः तुत्थः, वच धातोः उक्थं, ततः रिक्थं, ततः उक्तं बाहुल्काद् ऋचेरपि रिक्थं, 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 ऋक्थं धनं वसु, ततः सिच धातोः सिक्थम् इति च रूपं साधितम्। ततः अर्तेर्निरि इति सूत्रं पठितम्। तत्र ऋ धातोः नाम निरुपपदे सति ऋ धातोः तक् प्रत्ययः भवति। निर्वृथं साम इति उदाहरणं साधितं। ततः निशीथगोपीथावगथाः, नाम अत्र निशीथ गोपीथ अवगत इमे शब्दाः
थक् प्रत्ययान्ताः निपातिताः। इमानि एव च अत्र उदाहरणानि भवन्ति। ततः गश्चोदि इति उदाहरणं पठितं। तत्र उदुपसर्गे सति उदुपपदे सति गै धातोः थक् प्रत्ययः भवति। उद्गीतः इति उदाहरणं तत्र साधितं। तदनन्तरं समीणः इति सूत्रं पठितं। सम उपपदे सति इणधातोः थक् प्रत्ययः भवति। समिथः वह्निः सङ्ग्रामश्च इति उदाहरणं दृष्टं। ततः तिथपृष्ठगूथयूथप्रोथाः एते थक् प्रत्ययान्ताः शब्दाः निपातिताः। तिजेर्जलोपः च भवति। तिथः अर्थात् अनलः। ततः कामोऽपि अर्थः भवति इत्युक्तं। ततः पृष्ठं गूथं यूथं प्रोथः इत्यादीनि उदाहरणानि तत्र दृष्टानि। तदनन्तरं तत्र दीर्घं सूत्रम् अस्माभिः पठितुम् आरब्धं। स्फायि तञ्चि वञ्चि शकि क्षिपि क्षुदि सृपि त्रिपि दृपि वन्द्युन्दि श्विति वृत्यजिनी पदि मदि मुदि खिदि छिदि भिदि मंदि चंदि दहि दसि दम्भि वसि वाशि शीं हसि सिद्धिषुभिभ्यो रक् इति एतत् रक् प्रत्ययविधायकं सूत्रम् अस्माभिः पठितम्। इदं समग्रं तु न पठितं, परन्तु अस्य कानिचन उदाहरणानि दृष्टानि। तत्र वन्दधातुं यावत् रूपाणि दृष्टानि। तत्र स्फारं, तदनन्तरं तक्रं वक्रं शक्रः क्षिप्रं क्षुद्रः सृप्रः तृप्रः दृप्रः वन्द्रः एतानि उदाहरणानि अर्थविचारसहितानि अस्माभिः पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। वक्र इति वञ्चितधातोरूपं कित्वान्नलोपः न्यङ्क्वादित्वात् कुत्वम् आविद्धं कुटिलं भुप्रं वेल्लितं वक्रमित्यपि इत्यमरः। शक्र इति शक्लधातोः रूपं जिष्णोर्लेखर्षभः शकः शक्रः इति जयोधकुटजः शक्रः इति चामरः। शक्रः पुमान् देवराजे कुटजार्जुनभूरुहोः इत्यपि मेदिनी। क्षिप्रमिति क्षिप्रक्षुद्राभिप्सित पृथुपीवरबहुप्रकर्षार्था इत्यमरः। क्षुद्र इति कदर्थे कृपणक्षुद्र किंपचानमितं पचाः इत्यमरः। क्षुद्रः स्यात् अधम क्रूरकृपाणाल्पेषु एवं कृपाणाल्पेषु इति मेदिनी इत्यादि स्पष्टं। नाम अन्येषु उदाहरणेषु तथा विशेषः नास्ति, सर्वोऽपि स्पष्टः एव अस्ति इति, सर्वोऽपि विषयः स्पष्टः एव अस्ति इति व्याख्यात्रा तत्र उक्तम्। इति एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् उणादिषु द्वितीयस्य पादस्य प्रथमः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् उणादिषु द्वितीयस्य पादस्यास्य तत्र अस्माकं क्रमे द्वितीयः पाठः आरब्धः भवति। आम्, गतपाठः तु प्रथमः पाठः प्रवृत्तः, अधुना द्वितीयः पाठः आरब्धः भवति। अस्तु, तत्र इदानीं स्फायि तञ्चि वञ्चि इत्यादि सूत्रस्थः अग्रिमः धातुः भवति अग्रे। नाम अस्माभिः वदि अभिवादनस्तुत्योः एतावत् पर्यन्तं वन्द्रः इति उदाहरणं दृष्टम्। एतावत् पर्यन्तम् उदाहरणानि दृष्टानि। अधुना उन्दी क्लेदने इति भवति। वन्द्युन्दी इत्युक्तं खलु मध्ये।
अतः उन्दि क्लेदने इति धातोः रक् प्रत्ययः तत्र मूले दृश्यते उन्दो जलचरः, परन्तु रकः रेफः क्व गतः सः न खलु दृश्यते। न वा? अतः एतन्न युज्यते वा इति भाति। अतः रकः रेफः अत्र श्रूयेत किल, न वा? तत्र उन्द्रः जलचरः इति वा न उन्दधातुः रक् उन्द्र इति, अथवा वस्तुतः तदपि न स्यात्। यतः प्रकृते अनिदितां हलुबुधायाः किमिति इत्यनेन सूत्रेण अनिदिताः अस्य धातोः उन्दी इत्येतस्य नकारलोपे सति उद्र विभक्तिकार्ये कृते उद्रः इति रूपं स्यात्, न वा? अत्र पाठभेदान् यदि पश्यन्नस्मि तर्हि तत्र क्वचित् उन्द्रो जलचरः इति लिख्यते, क्वचित् तत्र उद्रः जलचरः इति लिख्यते। अपि च वस्तुतः कोशान् यदि पश्यामः तर्हि जलजन्तुविशेषार्थे अमरकोशादिषु उद्रः इत्येव दृश्यते, उन्द्रः इति तु न क्वापि दृश्यते। अतः इदं स्थलम् अतीव यत्नेन परिष्करणीयम् इति मम भाति। उद्र इत्येव अत्र उदाहरणं भवति। यतः रेफस्य एव श्रवणं यदि तत्र न स्यात् तर्हि ऋग्विधौ उन्दिधातोः पठनं किमर्थम्? अन्यत्र क्वचित् तादृशस्थले पठेत् यत्र केवलः अरूपः प्रत्ययः स्यात्, येन उन्दः इति रूपं सिद्ध्येत्, वा न वा? अतः इदं परिष्करणीयं भवतु। तर्हि मन्मते अत्र उद्रः इत्येव उदाहरणं भवतु। अस्तु, अग्रे श्वितावर्णे इति भवति खलु अग्रिमः धातुः। श्विति इत्येवं रीत्या मूले निर्दिष्टः वर्तते सूत्रे। तत्र श्वित्रं कुष्ठं, तर्हि श्वित् इति आदितधातुः सः श्वित् इति अवशिष्यते। प्रकृत स्फायितञ्चिवञ्चित्यनेन सूत्रेण रकि श्वित् र श्वित्रा विभक्तिकार्ये कृते श्वित्रम् इति सिद्ध्यति। कुष्ठं, कुष्ठस्य नाम इदं भवति। सम्यक्। ततः अग्रे वृतुवर्तने इति भवति। वृतधातोः रकि वृत्र इति जायते, कित्वात् लघुवतगुणः न भवति। वृत्र व्याख्याता मूले कथयति वृत्रो रिपौ ध्वनौ ध्वान्ते शैले चक्रे च दानवे इति एते अर्थाः भवन्ति अस्य। एतदनन्तरं मूले पूर्णविरामः स्थापनीयः, यतः विषयः अत्र सम्पन्नः भवति। अग्रे कथयति अजेर्वी, तत्र धातुः कः? अजगतिक्षेपणयोः इति धातुः अग्रिमः दृश्यते खलु। वृत्यजि, अजि अर्थात् अजगतिक्षेपणयोः, तस्य स्थाने अजेर्व्यघञपोः इत्यनेन सूत्रेण वि इति आदेशः। सम्यक्। ततः अजेर्व्यघञपोः इत्येतस्य कः अर्थः? तत्र अजधातोः स्थाने वि इति आदेशः भवति आर्धधातुके परतः घञपौ वर्जयित्वा इति। सम्यक्। अतः प्रकृतिनिमित्तानि सम्भवन्ति चेत् तर्हि अत्र रक् प्रत्ययः भवति। तर्हि वीरः विभक्तिकार्ये कृते वीरः इति सिद्ध्यति। सम्यक्। अग्रे धातुः भवति सूत्रे णीयप्रापणे, एवं खलु। मी इति दृश्यते खलु सूत्रमूले।
सः णीयप्रापण इति वर्तते। ततः रकि नीरं जलार्थे खलु प्रयुज्यते, अतः अयमपि शब्दः सिद्ध्यति। अग्रे धातुः अस्ति पदगतौ, पदि इति अस्ति खलु मूले। रकि पद्रः, कोऽर्थः? ग्रामः, ग्रामार्थे अयं शब्दः प्रयुज्यते। अग्रे धातुः अस्ति मदीहर्षे, मूले दृश्यते खलु मदि। रकि सति मद्रः, हर्षः, देशभेदश्च। मद्रपुरी चेन्नै इति नाम्ना अद्यत्वे उच्यते खलु, तत् कृते उच्यते मद्रः इति भावः। ततः मूले मुदीति धातुः अस्ति खलु, कः धातुः सः? मुदहर्षे। रकि सति मुद्रा, स्त्रीत्वविवक्षायाम् अदन्तलक्षणे टापि सति मुद्रा, मुद्रा प्रत्ययकारिणी इति कथयति। नाम प्रत्ययकारिणी, प्रत्ययकारिणी नाम तद् मुद्राविशेषः येन तत्र धनरूपता तस्याः भवति। दानादानं वस्तूनां येन वस्तुविशेषेण क्रियते। प्रत्ययकारिणी इति पदवाच्यता अपि भवति मुद्रा इत्येतस्य। सम्यक्। अग्रे खिदि इति धातुः दृश्यते मूले। खिद दैन्ये इति तत्र धातुः भवति वस्तुतः। रकि सति खिद्रः इति जायते रूपं, तदेव मूले उक्तं खिद्रो रोगो दरिद्रश्च। रोगः इत्यपि अर्थो भवति, दरिद्रः इत्यपि अर्थः भवति। ततः छिदि इति दृश्यते सूत्रे धातुः, छिदिरद्वैधीकरणे इति तत्र धातुः भवति। रकि सति छिद्रम् इति तत्र सिद्ध्यति। ततः भिदिर्विदारणे इति धातुः भवति, भिदि इति दृश्यते सूत्रे अपि अग्रे। रकि सति भिद्रं, तस्य अर्थं कथयति वज्रः, वज्रं। सम्यक्। छिद्रम् अर्थात् बिलं। ततः अग्रे मन्दि इति दृश्यते मूले। मन्दि, तत्र मदिस्तुतौ इति अस्ति धातुः, अतः नुमागमः भवति। इदित् अस्ति सः धातुः, अनिदिताम् इति प्रतिषयधातुना लोपः न भवति, अतः मन्द्र, मन्द्र विभक्तिकार्ये कृते मन्द्रः इति रूपं जायते। ध्वनिविशेषः कश्चन पर्वतविशेषोऽपि भवति मन्त्रः। ततः सूत्रे अग्रे चन्दी इति दृश्यते, अत्र धातुः भवति चन्दी चदि आह्लादने, नाम इदित् एव अयं धातुः भवति, अतः नुमागमः भवति। चन्द्र, चन्द्र विभक्तिकार्ये कृते चन्द्रः इति प्रयोगः तत्र सिद्ध्यति। ततः दहि इति दृश्यते अग्रे धातुः, वस्तुतः धातुः अत्र दः भस्मीकरणे इति भवति। व्याख्याता परन्तु पुनः कथयति किं, पचाद्यजिच्चन्द्रोऽपि इति, पचाद्यजिच्चन्दोऽपि, एवम् एवम् एवं चन्द्रः इत्यपि भवति, परन्तु नन्दिग्रहिपचादिभ्यो ल्युणिन्यच इति कृत्वा चन्दः इत्यपि भवति प्रयोगः इति भावः। तत्र कोशप्रामाण्यमपि ददाति ग्रन्थकारः। हिमांशुश्चन्द्रमाश्चन्द्रः शशीचन्दो हिमद्युतिः इति सिद्ध्यति। ततः अग्रे धातुः भवति दहि, दः भस्मीकरणे। सम्यक्। दह्रः, दः धातुः रकि दह्रः इति सिद्ध्यति। दह्रः अग्निः इत्युच्यते। तदनन्तरं सूत्रे अस्ति दसि धातुः अत्र भवति, दसु उपक्षये। तद्व्याख्याता एव कथयति दस्रः नाम दह्रोऽग्निः, दस्रः स्वैर्वैद्यः इति कोशपङ्क्तौ दस्रः इत्यपि उदाहरणमस्ति। तर्हि दस् धातोः रकि सति दस्रः इति सिद्ध्यति। स्वर्गस्य वैद्यः अश्विनीकुमारविशेषः, सः
दस्रपदवाच्योऽपि भवति इति स्वर्वैद्यनाम स्वर्गस्य वैद्यः इति भावः। ततः मूले सूत्रे दम्भि इति धातुः दृश्यते। तत्र दम्भुदम्भने इति धातुः भवति। दम्भधातोः रकि अनिदितां हलोपधायाः लोपः ङिति इत्यनेन न लोपे सति दभ्र दभ्र विभक्तिकार्यकृते दभ्रः इति प्रयोगः सिद्ध्यति। दभ्रः समुद्रः स्वल्पं च स्वल्पम् इत्यपि अर्थः तत्र भवति इति कथयति व्याख्याता। समीचीनं। ततः दम्भधातोः अग्रे धातुः भवति वस इति। सम्यक्। वस निवासार्थकः धातुः खलु भवति। अतः तत्र कथयति वसेः सम्प्रसारणे नाम प्रकृते सम्प्रसारणं क्रियते रकि परतः। वकारस्य उकारः पूर्वरूपत्वेन तत्र उकारः भवति। अतः उस् इति जायते। लक्ष्यम् अस्ति अस्माकम् उस्रः इति। उस्रः रश्मिः इति साधनीयम् अस्ति अस्माभिः। परन्तु ततः पूर्वं प्रकृते प्राप्यमाणस्य तत्र षत्वस्य निषेधार्थं मूर्धन्यस्य निषेधार्थं नाम उ इति इण अस्ति खलु। ततः पूर्वं ततः परतः तत्र सकारस्य षत्वं यथा न स्यात् तत् केन प्राप्तः तत्सर्वं वयम् अग्रे इदानीं द्रक्ष्यामः। अतः इदानीम् अग्रे यत् सूत्रं पठ्यमानं वर्तते तत् सूत्रम् अष्टाध्यायी सूत्रं वर्तते। सम्यक्। अतः तदधुना अत्र पठामः। तर्हि पश्यन्तु, आवश्यकतानुसारम् अष्टाध्यायी सूत्राणि कानिचन उणादिप्रकरणे अपि पठितानि दृश्यन्ते। सद्यः अत्र इदमेव अस्ति, अग्रे आयास्यति मानवः इति द्रक्ष्यामः। भवतु। व्याख्याता सूत्रं प्रति इङ्गितं करोति। नरपरसृपिसृचि। मूले सूत्रं पश्यामः। नरपरसृपिसृजि स्पृशि स्पृहि सवनादीनाम् इत्यस्ति। सम्यक्। तत्र सूत्रे प्रथमं पदं भवति न इति। तत्तु अव्ययपदं भवति। सम्यक्। ततश्च रपरश्च सृपिश्च सृजिश्च स्पृशिश्च स्पृहिश्च सवनादयश्च रपरसृपिसृजि स्पृशि स्पृहि सवनादयः तेषां रपरसृपिसृजि स्पृशि स्पृहि सवनादीनामिति षष्ठ्यन्तमिदं रूपं भवति। अत्र प्रथमं यद् पदं वर्तते रपर इत्यत्र बहुव्रीहिः भवति। रः परः यस्मात् सः रपरः। अपि च अन्तिमं यत् अवान्तरपदं वर्तते सवनादीनां तत्रापि बहुव्रीहिः भवति। सवनम् आदिः येषान्ते सवनादयः। सम्यक्। तेषां सवनादीनाम्। एवं बहुव्रीहि गर्भेतरेतरयोगद्वन्द्वसमासः प्रकृते भवति। समीचीनं। व्याख्याता कथयति रपर इति बहुव्रीहिः अपदान्तस्य मूर्धन्यत्यधिकृतं। सम्यक्। धातून् अत्र पठितान् धातून् अर्थसहितान् परिगणयति व्याख्याता। सृप्लु गतौ सृजविसर्गे स्पृश संस्पर्शे स्पृह ईप्सायां चुरादिः सवनादिः। सवनादिः यः धातुः तत्र सवनादिः धातुः न स्यात्, शब्दाः स्युः। अस्तु। गणः स्यात्। अस्तु। कथयति एतेषां द्वन्द्वात् षष्ठी इति। सवनादिः कश्चन गण एव वर्तते।
अस्तु किमुक्तं द्वन्द्वात् षष्ठी अस्ति भवतु नाम अवयवावयवी भावः षष्ठ्यर्थः अत्र स्थानषष्ठी नास्ति व्याख्यानात् अवयवावयवी भावः अत्र बोध्यः षष्ठ्याः अर्थः तथा तथा च एतदवयवस्य सकारस्य षत्वं न स्यादित्यर्थः एवं खलु रः परः यस्मात् तस्य अपि च सृपि सृजि स्पृशि स्पृहि एतेषाम् अपि च सवनादिगणे पठिताः सन्ति ये शब्दाः तेषां च तत्र नाम सकारस्य मूर्धन्यादेशः षत्वं न भवति इति भावः इदानीम् अग्रे गमनात् पूर्वं वयं प्रकृते सवनादिगणे के शब्दाः सन्ति तानपि सकृतगणपाठं दृष्ट्वा पठामः तत्र सवने सवने सूते सूते सोमे सोमे द्विः शब्दाः दृश्यन्ते तस्य द्विः पाठस्य प्रयोजनं तु द्रष्टव्यं सवनमुखे सवनमुखे किंसं किंसं किंसः किंसः अनुसवनम् अनुसवनं गोसनिं गोसनिम् अश्वसनिम् अश्वसनिं संज्ञायां बृहस्पति सवः शकुनिसवनं सोमे सोमे सुते सुते संवत्सरे संवत्सरे बिसं बिसं किसं किसं मुसलं मुसलं गोसनिम् अश्वसनिम् इति एते शब्दाः सवनादिगणे श्रूयन्ते समीचीनम् अधुना कथयति अपि च वयं क्व स्मः उस् रा इति यतः स्फायितञ्चिवञ्चि इत्यादि सूत्रे वसनिवासे इति धातोः रकिपरतः सम्प्रसारणे सति तत्र उस् र इति स्थितौ वयं स्मः तत्र प्रकृते रपरत्वस्य इदम् उदाहरणं रेफपरस्य सकारस्य सृप्यादीनां सवनादीनां च मूर्धन्यः न स्यात् इति तदेव अत्र कथयति पूर्वपदादिति प्राप्तः प्रतिषिध्यते इति वृत्तिर्भूयः अभिप्रायः इति वृत्तिर्भूयः अभिप्राया इति अत्र अस्ति विचारः पश्यामः व्याख्याता कथयति तथा च एतदवयवस्य सकारस्य षत्वं न स्यादित्यर्थः इत्युक्तं खलु मूलेऽपि उक्तः खलु सूत्रार्थः रेफस्य सकारस्य सृप्यादीनां सवनादीनां च मूर्धन्यः न स्यात् इति अग्रे पश्यामः उस्र इति कथयति वसधातोः रकि तस्य कित्वात् सम्प्रसारणे अनेन षत्वनिषेधे रूपम् एवं खलु तर्हि तत्र पूर्वपक्षः कश्चन पश्यन्तु नन्वत्र अनेन षत्वाभावकथनम् असङ्गतम् एवं खलु कथं षत्वाभावः अत्र उच्यमानः वर्तते उस्र इत्यत्र कुतः कथयति अस्य सूत्रस्य पूर्वदासंज्ञायामगः इति प्राप्तस्य षत्वस्य निषेधकतायाः वृत्त्यादिषु उक्तत्वात् सम्यक् अत्र तु पूर्वदासंज्ञायाम् इति विषयः एव नास्ति क्व उस्र इत्यत्र प्रकृते उस् इति यत्किमपि पदमस्ति वा न खलु उस् इति तु तत्र धातुः अस्ति नाम मूलतः अयं वस् इति धातुः वर्तते तस्मात् अस्माभिः रक् इति प्रत्ययः कृतः वर्तते सम्यक् अपि च नायं रक् स्वादिः यत् स्वादिषु सर्वनामस्थाने इत्यनेन वयं पदत्वं वदेम उस् इत्येतस्य अयन्तो स्वादिभिन्नः प्रत्ययः भवति स्वादिप्रकरणं तु चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयसूत्रात् स्वौजुस्मौट् इत्यतः आरभ्यते अतः पूर्वदासंज्ञायाम् अगः इति प्राप्तस्य षत्वस्य निषेधकतायाः वृत्त्यादिषु उक्तत्वात् नाम
वृत्त्यादिषु तत्र पूर्वदासंज्ञायामकः इत्युक्तं तस्य निषेधविधायकमिदं सूत्रं भवति, परन्तु प्रकृते पूर्वदात्संज्ञायाम् इत्यनेन षत्वस्य प्राप्तिः नास्ति तदेव कथयति अग्रे। अत्र तु न तेन षत्वप्राप्तिः, एवं खलु। अपि तु शासिवसीत्यनेन एव शासि वसि घसीनाञ्च इति तत्र वसि वसधातुः पठितः वर्तते, एवं खलु। इति आशङ्कायामः भूयोऽभिप्राय इति। अपि च शासि वसि घसीनाञ्च इत्यनेन किमुच्यते? शासि वसि घसि इत्येतयोः शासि वसि घसि इत्येतेषाञ्च इणकोः उत्तरस्य यकारस्य सकारस्य मूर्धन्यादेशः भवति। इणकुभ्यां परस्य येषां सस्य शः स्यात्, ऊषतुः ऊषुः इत्यादीनि रूपाणि भवन्ति। पूर्वं साधितानि सन्ति अस्माभिः। सम्यक्। अतः किं भूयोऽभिप्राय इति? भूयोऽभिप्राय नाम प्रायशः तथा उच्यते तत्र। भूयः वस्तु भूय इत्यस्य शब्दस्य पुनः इति अर्थः भवति। नाम तादृशः भूयः पुनरपि अभिप्रायः तस्य कश्चन वर्तते वृत्तिग्रन्थस्य। नाम केवलेन पूर्वपदासंज्ञायामकः इत्यनेन प्राप्तस्य षत्वस्य, एवं खलु। तत्र अपि च अत्र एकं परिष्कर्तुम् इच्छामि, क्षन्तव्यः। पूर्वपदात् संज्ञायामि इति न, पूर्वपदात् संज्ञायामकः इति तु णत्वविधायकं खलु सूत्रं। शूर्पणखा इत्यादयः तत्र प्रयोगाः अस्माभिः साध्यन्ते। अतः व्याख्याता अत्र भ्रान्तः, नितरां भ्रान्तः। सूत्रसङ्ख्या मूलसूत्रसङ्ख्या सम्यक् अस्ति पूर्वपदात्, अपि च समग्रं सूत्रं मूले लिखितं वर्तते। अतः एतत् परिष्करणीयं, सम्यक् धैर्येण परिष्करणीयम्। अयं प्रमादः अस्ति व्याख्यातुः। अस्तु, कथयति पुनः पठामः तर्हि। ननु अत्र अनेन षत्वाभावकथनम् असङ्गतं केन? पूर्वपदात् इत्यनेन। अस्य सूत्रस्य नैव नरपर इत्यनेन अस्य सूत्रस्य पूर्वपदात् इत्येवत्र भवतु इति प्राप्तस्य षत्वस्य निषेधकतायाः वृत्त्यादिषु उक्तत्वात् अत्र तु न तेन षत्वप्राप्तिः, अपि तु शासिवसि घसीनाञ्च शासिवसि इत्यनेनैव नाम तेन षत्वं प्राप्तं भवति इति आशङ्कायामः। भूयोऽभिप्रायः इति नाम पूर्वपदात् इत्यनेन प्राप्तमेव षत्वमेतेन निषिध्यते इति भूयोऽभिप्रायः। नाम इत्यनेन प्राप्तस्य षत्वस्य निषेधः भवति इति तु सामान्यतया तत्र कथनं वर्तते, प्रायशः कथनं वर्तते। वस्तुतः ततः अतिरिक्तेन शासिवसि घसीनाञ्च इत्यनेनापि प्राप्तस्य षत्वस्य निषेधः अत्र भवति इति वृत्तिग्रन्थस्य अभिप्रायः अवगन्तव्यः। भूयः अभिप्रायः वर्तते यस्याः सा वृत्तिः भूयोऽभिप्राया। पुनरपि तत्र कश्चन अभिप्रायः वर्तते इति भावः। सम्यक्। भूयः इत्यत्र आधिक्यार्थे अपि अव्ययं स्वीकर्तुं शक्यते। कथयति तस्मात् व्याख्यातारं पश्यन्तु। तस्मात् वृत्तिग्रन्थे एतन्निषेधकत्वस्यापि वृत्तिग्रन्थः प्रथमान्तं तत्। तस्मात् वृत्तिग्रन्थः एतन्निषेधकस्यापि बोधकः निषेधकत्वस्यापि बोधक इति बोधक एव इति भावः। अतः तदेव मूले कथयति खलु तेन शासिवसि इति प्राप्तमपि न। नाम शासिवसि घसीनाम् इत्यनेन प्राप्तं यन्नत्वं प्रकृते उस् र इत्यत्र क्षन्तव्यं प्राप्तं षत्वं यत् उस् र इत्यत्र तदपि एतेन निषिध्यते। सम्यक्। अतः तत्र उस्रः रश्मिः इति साध्यते इति प्रयोगः तत्र ज्ञातव्यः। सम्यक्। अत्र नाम रश्मिः नाम सूर्यकिरणविशेषः भवति खलु, तदर्थे इदम् उच्यमानं वर्तते। तत्र कोशवाक्यस्य उदाहरणं ददाति।
कोशं लक्ष्यीकृत्य उदाहरणं प्रस्तौति। किरणोस्रमयूखांशु। अस्तु, किरणोस्र अवग्रहः नापेक्षितः खलु। अत्र पाठे मध्ये अवग्रहः यः स्थाप्यमानः वर्तते सः न युज्येत। किरण उस्र गुणसन्धिः अत्र भवति, अतः अयम् अवग्रहः चिन्त्यः, नापेक्षितः। किरण उस्र मयूखांशु तदा खलु सेत्स्यति इदं। सम्यक्। इत्यमरादिति भावः। उस्रो वृषे च किरणे इति मेदिनी कोशे अपि वर्तते इति भावः। उस्रागौः इत्यपि अस्ति। माहेयी सौरमेयी गौरुस्रा माता च शृङ्गिणी इत्यमरः। एवं गोः अपि नामान्तरमिदं भवति इति भावः। सम्यक्। इदानीम् अत्र स्फायितञ्चि वञ्चि इति सूत्रस्य अन्येषामपि उदाहरणात् दर्शनात् पूर्वं वयं नरपरस्पृशिस्पृः इत्यादि सूत्रस्य अन्यानि उदाहरणानि, नाम षत्वनिषेधपराणि उदाहरणानि एकवारं वृत्तौ पश्यामः, नाम काशिकायां पश्यामः। यद्यपि ग्रन्थकारः गच्छता कालेन अग्रे तत्र उपस्थापयेत्, परन्तु वयं पश्यामः। तत्र रपर इत्येतस्य उदाहरणं विस्रंसिकायाः काण्डाभ्यां जुहोति। विस्रंसिका इति उदाहरणं दत्तमस्ति, चिन्तयामि। नरपर सृपि इत्यस्य विस्रब्धः इत्युक्तं, तत्र षत्वं न भवति। सृपि पुरा क्रूरस्य विसृपः सृजि वाचो विसर्जनात्। स्पृशि इत्यस्य उदाहरणं दत्तं, तत्र दिविस्पृशन्। स्पृहि इत्येतस्य उदाहरणं दत्तं, तत्र निस्पृहं कथयति। सवनादीनां सेवने सवने सूते सामे सवनमुखे किंस्यति संकिंसम्। इमानि उदाहरणानि दत्तानि सन्ति। अत्रापि तदेव णत्वस्य प्राप्तौ सत्यां तस्य निषेधः क्रियते। समीचीनम् इति गच्छता कालेन कदाचित् चर्चा भवेत्। कौमुद्यामपि नरपरिति सूत्रसम्बद्धः, परन्तु प्रकृते तत्र प्रसङ्गवशात् अस्माभिरपि तेषां किञ्चित् चिन्तनम् अथवा दर्शनं कृतं तावदेव। अग्रे पश्यामः। इदानीं स्फायितञ्चि वञ्चिति प्रकृतमनुसरामः। अग्रे वसि एतदनन्तरं वाशि इति दृश्यते सूत्रे। वाश्रुशब्दे इति धातुः भवति तत्र ग्रन्थे। वाश्रो दिवसः, नाम वाशधातोः रखि सति वाश्रः इति सिद्ध्यति दिवसार्थे। वाश्र इति वाश्रधातोः रूपम् इति कथयति। अग्रे तत्र धातुः पठितः वर्तते सूत्रे शीङ् स्वप्ने। तस्मात् रप्रत्ययः क्रियते चेत् शीर इति भवेत् खलु। परन्तु वाशधातोः रकि इतोपि उक्तं मूले किं वाश्रं मन्दिरम्। शीरः अजगरः सर्पविशेषः भवति खलु। तस्मात् शीधातोः, नाम शेते आधिक्येन प्रायः शीधातोः रकि सति शीरः इति सिद्ध्यति। ततः हसि इति धातुः उक्तः। हसे हसने इत्यस्ति। तत्र एदितधातुः भवति। हसधातोः रकि सति हस्र इति जायते। मूले उक्तं हस्रो मूर्खः, मूर्खस्य नाम भवति। अग्रे सिधि अर्थात् शिधगत्याम् इति धातुः भवति। तस्मात् रकि सति सिद्ध्र इति जायते। सिद्ध्रः साधुः इत्युक्तम्। तदनन्तरं शुभि अन्तिमः धातुः भवति। शुभदीप्तौ दीप्त्यर्थकः। शुभधातुः रकि सति शुभ्र इति सिद्ध्यति।
शुभ्रं सम्यक्। शुभ्रशब्दस्य अर्थः श्वेतं धवलं सुन्दरं वा। अग्रे कथयति बाहुलकात् मुसेरक् मुस्रं। बहुलम् आश्रित्य मुसखण्डने इति धातुः तद् व्याख्याता कथयति मुस्रम् इति मुस्खण्डने इत्यस्माद् रूपं रकि सति मुस्र कित्वात् लघुपदगुणः न भवति। मुस्र विभक्तिकार्ये कृते मुस्रम् इति सिद्ध्यति। मुस्रम् उदश्रु एवं खलु। मुस्रम् उदश्रु उदश्रु इत्येव उक्तम् अस्ति खलु। बाहुलकात् मुसेरक् मुस्रम् उदश्रु। अत्र क्वचित् पाठः मुस्रम् अश्रु इत्यपि दृश्यते। उद उपसर्गः यदि योजितः तदा तु तत्र उदश्रु इति भवत्येव खलु। समीचीनम्। अस्तु, अग्रे पश्यामः। मुस्रम् अश्रु इत्यपि पाठः नाम अश्रुणः नामान्तरं भवति। उदश्रु इत्यत्र उदुपसर्गपूर्वकत्वात् कः अर्थः विवक्षितः इत्येतदर्थं कोशः द्रष्टव्यः भवतु। अग्रे कथयति अग्रे सूत्रान्तरं वर्तते। अस्मिन् सूत्रे नाम स्थायी वञ्चितञ्चेति एतावता सम्पन्नं भवति। इदानीम् अग्रे पठनीयं वर्तते। व्याख्याता अग्रे अग्रिमसूत्रं प्रति इङ्गितं करोति। मूले व्याख्यायां च समानं सूत्रं समग्रं पठितं वर्तते। पठामः। चकिरम्यो रुच्चोपधायाः इत्यस्ति। तत्र चकिरम्योः इति षष्ठीविभक्तेः द्विवचनान्तं पदं भवति। उतिति प्रथमान्तं भवति। उपधायाः इति षष्ठ्यन्तं भवति। चकिश्च रमिश्च चकिरमी तयोः चकिरम्योः एवं विग्रहः अत्र ज्ञेयः। स्फायितञ्चि वञ्चि इति सूत्रात् प्रकृते रक् इत्यनुवर्तते। सम्यक्। तत्र व्याख्याता कथयति सूत्रार्थं चकतृप्तौ रमुक्रीडायाम् आभ्यां रक् प्रत्ययः। सम्यक्। उपधायाः उकारश्च इत्यर्थः। सम्यक्। तर्हि चक्र चुक्र चुक्र इति भवेत् खलु। चुक्र इति मूले पश्यन्तु। चुक्रम् अम्लद्रव्यं तद् कथयति व्याख्यातापि सहस्रवेधी चुक्रोम्लवेतसः इत्यमरः एवं। द्वितीयः धातुः कः रम्। अत्रापि रमधातोः रक् उपधायाः उत्वञ्च रुम्र रुम्र रुम्रो ऋणः इत्यपि अस्ति। एवं खलु। अरुणोदयकालविशेषः अथवा अरुणवर्णविशेषः रुम्रपदवाच्यः भवति। सम्यक्। एतावानेव विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च अग्रे सूत्रं दृश्यते। वौकसेः। वौ इति सप्तम्यन्तं कसेः इति पञ्चम्यन्तं स्फायितञ्च इत्यादिसूत्रात् रक् इत्यनुवर्तते। चकिरम्यो रुच्चोपधाय इत्यतः उत् उपधायाः इति च अनुवर्तते। व्याख्याता कथयति कासागतौ विपूर्वात् अस्मात् नाम कसगतौ इति यः धातुः विपूर्वकः वर्तते तस्मात् रक् स्यात्। रक् इति प्रत्ययः भवति। उत्तञ्चोपधायाः उपधायाः उत्वञ्च भवति इति। सम्यक्। विकुस्र इति रूपम् इति अग्रे कथयति। विकुस्र तर्हि विकस् र उत्वं विकुस्र विकुस्र इति मूले
विकुस्रश्चन्द्रः। ओः, चन्द्रस्य बहूनि नामानि सन्ति भोः। विकुस्रः इत्यपि चन्द्रस्य नाम भवति। अस्तु, अग्रिमं सूत्रं पश्यामः। अमितम्योर्दीर्घश्च इत्यस्ति। तत्र अमितम्योः इति षष्ठ्यन्तम्, अत्रापि नाम चमिकम्योः इत्यत्र षष्ठी पञ्चम्यर्थे आसीत्। अमितम्योः इत्यत्रापि पञ्चम्यर्थे एव षष्ठी वर्तते। अमिश्च तमिश्च अमितमी, तयोः अमितम्योः षष्ठी द्विवचनं। दीर्घः इति प्रथमान्तं, च इति अव्ययपदं भवति। सम्यक्। आं, तर्हि प्रकृते आम्, अत्रापि स्फायितञ्चिवञ्चि इत्यतः रक् इति अनुवर्तते। धातोः दीर्घश्च भवति, तदेव व्याख्याता अपि कथयन् अस्ति। अङ्गत्यादिषु तमुकाङ्क्षायां आभ्यां रक् प्रत्ययः प्रकृतेः अचः दीर्घश्च इत्यर्थः। तर्हि अं रक् दीर्घः आं र इति सिद्ध्यति। पर्यायशब्दान् कोशं पुरस्कृत्य कथयति। आम्रश्चूतो रसालोऽसौ इति। असौ इत्यनेन पुल्लिङ्गता स्फोर्यते। चूतः, रसालः, आम्रः इति एते समानार्थकाः शब्दाः भवन्ति। तं धातोः रकि दीर्घे च सति ताम्र व्याख्याते। तुमधातोः रूपं धातुविशेषः भवति। धातुविशेषो नाम व्याकरणशास्त्रस्थधातुः न लोकस्थः धातुविशेषः। सम्यक्। अग्रिमं सूत्रं पश्यामः। निन्देर्नलोपश्च इत्यस्ति। तत्र निन्देः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। नलोपः इति प्रथमान्तं, च इति अव्ययम्। नस्य लोपः नलोपः, अथवा नकारस्य लोपः नलोपः। स्फायिवञ्चितञ्चित्यतः रक् अनुवर्तते। व्याख्याता कथयति। किं कथयति चेत् णिदि कुत्सायाम् इति धातुः पूर्वं पठितः खलु। अस्मात् धातोः रक् प्रत्ययः तत्सन्नियोगेन धातोर्नकारस्य लोपश्च इत्यर्थः। सम्यक्। अतः प्रकृते निन्द् र आम् नकारस्य लोपः। परन्तु इदित् यदि अस्ति एषः, तर्हि अनिदिताम् इत्यनेनैव शक्यते स्म खलु। इदित्वान् नुमित् तस्य लोप इत्यर्थः। सम्यक्। तेन न प्राप्तं। सत्यं सत्यं। ते अनिदिताम् इत्युच्यते खलु। अयं तु इदित् अस्ति। अनिदिताम् इति निषेधवशादेव अत्र न लोपः न प्राप्तः। अतः अत्र विचिन्त्येव सम्यक्तया उक्तम्। यद्यपि शाकटायन ऋषिः पूर्वम् अस्ति, परन्तु तस्य व्याकरणेपि नूनम् अनिदितां हलोदः यः इति काचित् व्यवस्था स्यात्। अत एव सः अत्र नलोपश्च इत्युक्तवान् इति येषां मते शाकटायनरचितानि उणासूत्राणि। अस्तु, अग्रे इदित्वान् नुमि तस्य लोपः इत्यर्थः। अस्तु, तर्हि निद्रा अदन्तलक्षणे टापि सति निद्रा इति भवति। व्याख्याता कथयति। स्यान्निद्रा शयनं स्वापः इत्यमरः। निद्रा स्वापः शयनम् इति एते पर्यायशब्दाः भवन्ति इति बहवः। अग्रे सूत्रम् अग्रिमं पश्यामः। व्याख्यायां मूले व्याख्यायां च सूत्रं दृश्यते अग्रे। अर्धेर्दीर्घश्च इति। अर्धेः इति पञ्चम्यन्तं, दीर्घः इति प्रथमान्तं, च इति अव्ययं। स्फायितञ्च इत्यादिना इत्यादितः रक् इत्यनुवर्तते। व्याख्याता कथयति। अर्धगतौ याचने च अस्मात् रक् प्रत्ययः
धातोः दीर्घश्च इत्यर्थः। इति भवति। सम्यक्। आर्द्रम् इति रूपम्। तर्हि अर्ध र एतेनैव सूत्रेण दीर्घ आर्द्रं व्याख्यातः। आर्द्रं सार्द्रं क्लिन्नं तिमितम् इत्यमरः इति पर्यायशब्दाः भवन्ति। अग्रिमं सूत्रमूले व्याख्यायां च दृश्यते शुचेर्दश्च। शुच शुचेः इति पञ्चम्यन्तं, दः इति प्रथमान्तं, च इति अव्ययं। तत्र दकारः द इत्यत्र अकारः उच्चारणार्थः। व्याख्यातः सूत्रार्थं कथयति शुचशोके अस्मात् ऋक् धातोर्दकारश्चान्तादेशः। सम्यक्। उपधायाः दीर्घश्च इत्यर्थः। दीर्घश्च इत्यपि अनुवर्तते इति भावः। तर्हि शुच् र शुद् र उपधा दीर्घे सति शूद् र शूद्र विभक्तिकार्ये कृते शूद्रः इति सिद्ध्यति। व्याख्यात अमरः कथयति शूद्राश्चावरवर्णाश्च वृषलाश्च जघन्यजाः इत्यमरः इति अमरे तस्य नामान्तराणि उक्तानि वर्तन्ते। सम्यक्। ततः अग्रे अग्रिमं सूत्रं भवति दुरीणो लोपश्च इति। तत्र दुरि इति सप्तमीविभक्तेः एकवचनान्तं भवति, इणः इति पञ्चम्यन्तं, लोपः इति प्रथमान्तं, च इति अव्ययम्। सम्यक्। तत्र स्फायितञ्च इत्यादिसूत्रात् रक् इति अनुवर्तते। व्याख्यातसूत्रार्थं कथयति इणगतौ इत्यस्मात् दुर्युपपदे नाम दुर् इति उपपदे रक् स्यात् धातोर्लोपश्च इत्यर्थः। तत्र उदाहरणं तु साधनीयं वर्तते। दूरं मूले उक्तं खलु दुःखेन ईयते प्राप्यते इति दूरम्। एवं खलु। व्याख्याता कथयति रकि रोरीति रेफस्य लोपे नाम स्थितिः तत्र दुर् इति अस्ति खलु। दुर् एतस्मात् दुर् उपपदात् इणधातोः रक् धातोः च लोपः। का स्थितिः जाता? दुर् र रोरि इत्यनेन रेफस्य लोपः। दु र ढ्रलोपे व्याख्यातः लोपे ढ्रलोपे इति दीर्घ ढ्रलोपे पूर्वस्य दीर्घोणः दू र दूर दूरेण ईयते। एवं खलु। नाम प्राप्यते इति भावः। अतः दूरशब्दे अपि व्युत्पत्तिगतः विशेषः भवति। सम्यक्। दूरं विभक्तिकार्ये कृते दूरम् इति च सिद्धं भवति रूपम्। अग्रिमं सूत्रम् मूले व्याख्यायां च दृश्यते कृतेश्चः क्रूचा इति अस्ति। तत्र कृतेः इति पञ्चम्यन्तं भवति, छः इति प्रथमान्तं भवति, क्रू इति लुप्तप्रथमाकं भवति, च इति अव्ययम्। स्फायितञ्चि इत्यतः रक् इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति कृतिछेदने इत्यस्मात् रक् स्यात्। एवं खलु। प्रकृतेः अन्त्यस्य तकारस्य छकारादेशः। पुनः पठामि। कृति इत्यस्मात् रक् स्यात्। अस्तु। प्रकृतेः अन्त्यस्य तकारस्य छकारादेशः। सम्यक्। कृ छ र
क्रू इति अनेकाल्त्वात् सर्वादेशश्च स्यादित्यर्थः। सम्यक् इत्यस्ति। न क्रू इति आदेशः अपि भवति इति। तर्हि कृतधातोः कृति इति ईदितधातोः रक् प्रत्ययः तकारस्य छकारादेशः कृच्छ नाम कृतर कृच्छर कृच्छ्र विभक्तिकारे कृते कृच्छ्रम् इति सिद्ध्यति। पक्षे रकि परतः कृत् इति प्रकृतेः स्थाने क्रू इति सर्वादेशः अनेकाल्चित् सर्वस्य क्रूर विभक्तिकारे कृते क्रूरः इति च सिद्ध्यति। सम्यक् इति अत्र रूपाणि भवन्ति। व्याख्याता कथयति स्यात् कष्टं कृच्छ्रमाभीलं त्रिष्वेषां भेद्यगामि यत् देवभूयादिकं तद्वत् कृच्छ्रं सान्तपनादिकं नृंशसो घातुकः क्रूरः प्रायो धूर्तस्तु वञ्चकः इत्यमरः इति कृच्छ्र क्रूर शब्दसम्बद्धः कोशः अत्र उक्तः। सम्यक् अग्रिमं सूत्रं पश्यामः। रोदेर्णिलुक्च इति दृश्यते मूले व्याख्यायां च सूत्रं। तत्र रोदेः इति पञ्चम्यन्तं णिलुक् इति प्रथमान्तं च इति अव्यये मणेः लुक् णिलुक्। सम्यक् तत्र रोदयतीति रुद्रः। ततः पूर्वं सूत्रार्थम् अपि पश्यामः। स्थायितञ्च इत्यतः रक् इत्यनुवर्तते। व्याख्यात्र सूत्रार्थः उच्यते रुदिर अश्रु मिमोचन इति जातं तत्र वि इति कर्तव्यः। सम्यक् रुदिर अश्रु विमोचने ण्यन्तात् अस्मात् रक् प्रत्ययः णेर्लुक्श्च स्यात्। सम्यक् ततः आम् रोदि रुद् धातुः णिचि रोदि रक् रोदि रु रोदि र। सम्यक् अपि च किमुच्यते णेर्लुक् च स्यात्। लुग् विहितः वर्तते। पश्यन्तु तदेव कथयति व्याख्याते णेर्णिटिति लोपे सिद्धे लुग् वचनं प्रत्ययलक्षणेन गुणाभावार्थम् अन्यथा प्रत्ययलक्षणम् आश्रित्य गुणः भवति स्म। तर्हि तु रौद्रः इति रूपं भवति स्म। अतः लुका लुप्तत्वात् नलुमताङ्गस्य इति कृत्वा प्रत्ययलक्षणं न भवति। अतः रुद्र रोदयति इति रुद्रः इति रूपं सिद्धम् अत्र भवति। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे अत्र भवति। सम्यक् अग्रिमं रूपं पश्यामः। व्याख्यात्र किमुक्तं रोदयति इति रुद्र इति रकिरूपम् अस्तु भवतु नाम। अग्रे सूत्रं वर्तते तत् पठामः। वस्तुतः अग्रिमसूत्रे विशिष्टाः विचाराः सन्ति। विचाराः च किञ्चित् सुदीर्घाः प्रवृत्ताः। नाम अस्माकं पाठस्य अवशिष्टे परिमिते काले अग्रिमसूत्रस्य विचाराः सम्पादयितुं न शक्याः। यद्यपि आरम्भः कर्तुं शक्यते परन्तु अस्माकं समयः अस्य पाठस्य समाप्तपर्यायः। अतः बहुलमन्यत्रापि संज्ञात् छन्दसोः इति विषयं वयं नाम एतत् सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं श्रौत्रार्हन्ति च निरौण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभ्रविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
उणादिषु द्वितीयस्य पाठस्य द्वितीयस्य पादस्य द्वितीय एषः पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।